गंगा गीता च गायत्र्य पिच तुलसिका गोपिका चंदनं तत् सालक्रामादिपूजा परपुरुष तदैकादशी नामवर्णा एतान्यष्टाव्ययत्नान्ययि कलिचमये त्वत्प्रसाद प्रवृत्त्या क्षिप्रं मुक्तिप्रदानीत्य पितातु ऋषयः तेषु मां सज्जयेताः। दशक 37 सांद्रानंद तनोहरे ननुपुरा दैवासुरे संगरे त्वत्कृत्ता अपि कर्मशेषवशतः येते नयादा गदिं तेषां भूतल जन्मनां दिदिभुवां भारेन दूरार्दिता भूमिः प्राप विरिञ्चमाश्रितपदम् देवैः पुरैवागदैः हा हा दुर्जन भूरिवारमदितां पातो निदौ पादुकां एतां पालय हन्त मे विवशतां सम्पृच्छ देवानिमान् इत्यादि प्रचुर प्रलाप विवशां आलोक्य दाता महीं देवानां वदनानि वीक्ष्य परितः दद्यौ भवन्तं हरे ऊचे चाम्बुजभूरमूनयि सुराः सत्यं दरिद्र्या वचः नन्वस्या भवतां च रक्षणविदौ दक्षो हि लक्ष्मीपतिः सर्वे शर्वपुरःसरा वयमितः गत्वापयो वारिधिं नत्वा तं स्तु महे जवादित्ययुः साकं तवाकेतनं ते मुग्धानिलशालिदोक्तजलदेहे तीरं गदा संगताः यावत्त्वत्पदचिन्तनैकमनसः तावत् सपादो जभूः त्वत्वाचं हृदये निशम्य सकलान् आनन्दयन्नूचिवान् आख्यातः परमात्मना स्वयमहं वाक्यं तदा कर्ण्यतां जाने दीनदशामहं दिविशदां भूमेश भूमिर्नृपैः तक्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना देवा वृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मत्सेवार्धमिति त्वदीयवचनं पातो जभूरुचिवान् श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापित स्वातेष्वीशकदेषु तावक कृपा पीयूष तृप्तात्मसु विज्ञादे मधुरा पुरे किल भवत् सानिध्य पुण्योत्तरे धन्यां देवकनन्दनामुदवहत् राजा सशूरात्मजः उद्वाहावसितौ तदीय सहजः कंसोदसम्मानयन् एतौ सूततया गतः पदिरदे व्योमोत्तयाद्वद्गिरा अस्यास्त्वामधिदुष्टमष्टमसुतः हन्तेति हन्तेरितः सन्त्रासात् सदुहन्तु मन्दिकगतां तन्वीं कृपाणी मदात् गृह्णानश्चिकुरेषु तां कलमतिः शौरेश्चिरं सान्त्वनैः नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतोदयादो गृहान् आद्यं त्वत्सहजं तदार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि देवपुष्टकरुणा दृष्टा हि धीरे कदा तावत्त्वन्मनसैव नारदमुनिः
रोचे स भोजेश्वरं यूयं नन्वसुरासुराश्च यदवः जानासि किं न प्रभो मायावीसहरिर्भवत्पदकृते भावीसुरप्रार्थनात् इत्याकर्ण्ययदूनदूदुनदसौ शौरेश्च सूनू नहन् प्राप्ते सप्तमहर्पदा महिपतौ त्वत्प्रेरणान्मायया नीते माधवरोहिणीं त्वमविभोः सच्चेत् सुखैकात्मकः देवज्ञा जडरं विदेशित विभो संस्तूयमानः सुरैः सत्त्वं कृष्णविदूय रोकपटलीं भक्तिं परां देहि मे नारायण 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 नारायण